सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। अष्टमश्लोकस्य व्याख्यानं प्रवर्तते। तत्र स्वप्नावस्था विचार्यमाणा अस्ति। स्वप्नदृश्यानि अविद्याविकाराणि वा अविद्याविकाराः वा अंतःकरणविकाराः वा इत्यत्र सिद्धान्तिना स्वप्नदृश्यानां न अंतःकरणविकारत्वपक्षः किन्तु अविद्याविकारत्वपक्षः आश्रितः। प्राप्तमिदं सम्यक्। अविद्याया एव सर्वत्र तस्मात् पूर्वमेव किञ्चित् द्रष्टव्यम्। तत्र मन एव गजतुरगाद्यर्थाकारेण विवर्तते, अविद्यावृत्त्या च ज्ञायते इति केचित्। अयम् एकः पक्षः। अपरः पक्षः अविद्या एव शुक्तिरजतादिवत् स्वप्नार्थाकारेण परिणमते। द्वितीये पक्षे अविद्या एव गजाद्याकारेण परिणमते। नाम स्वप्नदृश्यानि अंतःकरणपरिणामानि न भवन्ति, किन्तु अविद्यापरिणामाः ज्ञायते च अविद्यावृत्त्या एव ज्ञायन्ते। तत्तु पक्षयोः द्वयोरपि समानम् एव। अविद्यावृत्त्या एव ज्ञायन्ते इत्येतत्, किन्तु एकस्मिन् पक्षे स्वप्नदृश्यानि अंतःकरणपरिणामाः, अन्यस्मिन् पक्षे स्वप्नदृश्यानि अविद्यापरिणामाः इति अनयोर्पक्षयोर्मध्ये भेदः। कः पक्षः श्रेयान् इति पृष्टे सति सिद्धान्ती ब्रूते उत्तरः पक्षः श्रेयान् इति। इत्युक्ते स्वप्नदृश्यानि अविद्यापरिणामाः इत्ययं पक्षः एव श्रेयान्। तत्र हेतुः अविद्याया एव सर्वत्र अर्थाध्यासज्ञानाध्यासोपादानत्वेन क्लृप्तत्वात्
अन्यत्र शुक्तिरजतादिषु स्थलेषु अपि अविद्यायाः एव अर्थाध्यासज्ञानाध्यासोभयोरपि उपादानत्वेन क्लृप्तत्वात् अत्रापि स्वप्ने अपि तथैव कल्पना युज्यते। यत् अन्यत्र क्लृप्तं वर्तते, अन्यत्र इत्युक्ते जाग्रदवस्थायां यदा कश्चन अध्यासो भवति तत्र अस्माभिः अर्थाध्यासः ज्ञानाध्यासः इति अध्यासद्वयम् अङ्गीक्रियते। अर्थाध्यासः इत्युक्ते दृश्यमानः यः अध्यस्तः पदार्थो वर्तते सः अर्थाध्यासः इत्युच्यते। ज्ञानाध्यासः इत्युक्ते तस्य अध्यस्तस्य विषयस्य ज्ञानं यद्वर्तते वृत्त्यात्मकं तत् ज्ञानाध्यासः इत्युच्यते। अध्यस्तस्य विषयस्य यत् वृत्तिज्ञानं वर्तते तदेव ज्ञानाध्यासः इत्यभिधीयते। प्रायः अध्यासविषये जनाः एवं कल्पयन्ति, तत्र कोऽपि अर्थः नास्ति, केवलं ज्ञानं वर्तते इति जनाः कल्पयन्ति। किन्तु सिद्धान्ते तथा नास्ति। अध्यासः यदा अध्यासः भवति तदा वृत्त्यात्मकं किञ्चित् ज्ञानम् अपि भवति, तेन सह प्रातिभासिकः कश्चन पदार्थोऽपि भवति तत्र। यथा शुक्तौ रजताध्यासः इत्युक्ते तत्र केवलं रजतस्य ज्ञानम् इति न, तत्र प्रातिभासिकं रजतम् अपि तत्र वर्तते। सिद्धान्ते विषयं विना ज्ञानं नाङ्गीक्रियते। यदि किञ्चित् ज्ञानं वर्तते, प्रमात्मकं वा भ्रमात्मकं वा, तस्य कश्चित् विषयः भवितव्यः इति सिद्धान्तेन अङ्गीक्रियते। तथैव अध्यासः यदा भवति तदा तत्र ज्ञानाध्यासः अस्ति, अर्थाध्यासोऽपि वर्तते। शुक्तिरजतादिषु स्थलेषु अविद्या एव अर्थाध्यासाकारेण परिणमते, अविद्या एव ज्ञानाध्यासाकारेणापि परिणमते इति अङ्गीक्रियते। यथा तत्र आदौ अध्यासस्थले किं भवति इति चेत् आदौ तत्र अधिष्ठानस्य ज्ञानं भवति। अधिष्ठानस्य सामान्यांशस्य ज्ञानं भवति। यथा इयं शुक्तिः इत्यत्र इदमंशस्य ज्ञानं भवति। तत् ज्ञानं तु अन्तःकरणवृत्त्यात्मकम् एव भवति। किन्तु तत्र तदा किं भवति, तत्र शुक्तौ अविद्या वर्तते। शुक्तौ यत् चैतन्यं वर्तते तदवच्छिन्ना अविद्या अस्ति। शुक्तौ यत् चैतन्यं वर्तते खलु,
शुक्त्यवच्छिन्नं चैतन्यं शुक्तेः अधिष्ठानरूपं शुक्त्यवच्छिन्नं चैतन्यमस्ति। तस्मिन् चैतन्ये या अविद्या अस्ति तच्चैतन्याश्रिता या अविद्या वर्तते सा अविद्या रजताकारेण परिणमते। तदा तत्र अर्थाध्यासः अस्ति इति वक्तुं शक्यते। शुक्त्यवच्छिन्न अविद्या रजताकारेण प्रातिभासिकरजताकारेण परिणमते। तत् प्रातिभासिकं रजतम् एव अर्थाध्यासः इत्युच्यते। तदा किं भवति? इदानीम् इदमंशस्य एव ज्ञानं वर्तते अस्माकम् एतावत्पर्यन्तं, किन्तु तदा किं भवति? यदा सः प्रातिभासिकः रजतः उत्पन्नः तदा अस्माकम् अन्तःकरणे या अविद्या वर्तते, अंतःकरणवृत्तौ या अविद्या वर्तते सा अविद्या ज्ञानाध्यासाकारेण परिणमते। इत्युक्ते रजताकार अविद्यावृत्तिरूपेण परिणमते। तत्र रजताकारा काचित् अविद्यावृत्तिः उद्भवति। सा अविद्यावृत्तिरेव प्रातिभासिकं रजतं विषयीकरोति। तदेव सा अविद्यावृत्तिरेव ज्ञानाध्यासः इत्युच्यते इत्यस्माकं प्रक्रिया। अत्र किम् अवगन्तव्यमिति चेत् अर्थाध्यासाकारेण अपि अविद्या एव परिणमते, ज्ञानाध्यासाकारेण अपि अविद्या एव परिणमते। तत्र अध्यासस्थले इदमंशविषयिका या वृत्तिर्वर्तते सा तु अन्तःकरणवृत्तिः, किन्तु तत्र रजताकारा या वृत्तिरस्ति सा अन्तःकरणवृत्तिरिति अस्माभिर्नोच्यते। रजताकारा या वृत्तिरस्ति सा अन्तःकरणवृत्तिः इत्यस्माभिर्नोच्यते। सा वृत्तिः अविद्यावृत्तिः, नाम अविद्या एव वृत्त्याकारेण परिणता तिष्ठति। इत्युक्ते अर्थाध्यास ज्ञानाध्यासयोः उभयोरपि उपादानत्वेन तत्र अविद्या एव क्लिप्ता वर्तते, अविद्या एव स्वीकृता वर्तते। यदि तत्र अविद्या एव उपादानत्वेन स्वीकृता अस्ति तर्हि स्वप्ने अपि तथैव स्वीकारो युक्ततरः इति आचार्याणाम् अभिप्रायः। अन्यत्र प्रातिभासिकस्थले प्रातिभासिक नाम अध्यासस्थले यत् उपादानत्वेन क्लुप्तं तदेव स्वप्ने अपि प्रातिभासिकस्थले प्रातिभासिकदृश्यस्थले उपादानत्वेन कल्प्यते इति चेत् उत्तमम् इति आचार्याणाम् अभिप्रायः। सर्वत्र
अर्थाध्यासज्ञानाध्यासोपादानत्वेन क्लृप्तत्वात् अविद्यायाः एव क्लृप्तत्वात् स्वप्नेपि तथैव कल्पनं वरम्। मनोगत वासनानिमित्तत्वेन च क्वचिन्मनः परिणामत्वव्यपदेशात् तदा कश्चन एवं पृच्छेत्, यदि अविद्या एव स्वाप्नविषयाणाम् उपादानं तर्हि क्वचित् शास्त्रेषु स्वाप्नविषयाः मनःपरिणामाः इति कथमुच्यते इति। यदि क्वचित् तादृशं वाक्यं वर्तते चेत् तस्य अभिप्रायः एवम् अवगन्तव्यः। कथम् अवगन्तव्यः इत्येतदुच्यते, मनोगतवासनानिमित्तत्वेन तत्र वस्तुतः मनः उपादानकारणं न भवति। स्वप्नदृश्यानाम् उपादानकारणं मनः न भवति, किन्तु मनोगताः याः वासनाः सन्ति ताः वासनाः स्वाप्नविषयाणां निमित्तं भवति, निमित्तानि भवन्ति इत्येव तादृशस्य वाक्यस्य अभिप्रायः। मनोगतवासनानिमित्तत्वेन स्वप्नदृश्यानां स्वप्नविषयाणां मनोगतवासनानिमित्तत्वेन क्वचित् शास्त्रेषु मनःपरिणामत्वव्यपदेशात् स्वप्नदृश्यानां मनःपरिणामत्वं क्वचिदुक्तम् उक्तं दृश्यते, किन्तु तस्य अभिप्रायः वस्तुतः स्वप्नविषयाः मनःपरिणामाः इति न। अपि तु मनसि याः वासनाः सन्ति ताः वासनाः स्वप्नदृश्यानां निमित्तकारणानि भवन्ति इत्येतावन्मात्रमेव तस्य अभिप्रायः। इदानीम् अन्योपि कश्चन प्रश्नः प्रदर्श्यते। ननु तदा मनसो ननु तदा मनसः दृश्याकारपरिणामानभ्युपगमे द्रष्टृत्वसम्भवेन आत्मनः स्वयं ज्योतिष्ट्वा सिद्धिः इति चेत् इति अपरः आक्षेपः। यदि अविद्या एव स्वाप्नदृश्यानाम् उपादानत्वेन स्वीक्रियते तर्हि तत्र अन्या काचिद् आपत्तिर्भवति। तत् किमिति चेत् बृहदारण्यकोपनिषदि अत्रायं पुरुषः स्वयं ज्योतिर्भवति इत्यस्ति। तत्र आत्मनः स्वयं ज्योतिष्ट्वावगमनार्थं स्वप्नावस्था आश्रिता वर्तते। जाग्रदवस्थायाम् आत्मनः स्वयं ज्योतिष्ट्वं स्पष्टतया अवगन्तुं न शक्यते। कुतो न शक्यते इति चेत् तत्र बाह्यानि ज्योतिंषि वर्तन्ते। सूर्यादीनां
बाह्यानां ज्योतिषां सत्त्वे आत्मनः स्वयं ज्योतिष्त्वं स्पष्टतया अवगन्तुं न शक्यते। यद्यपि आत्मा स्वरूपेण स्वयं ज्योतिः, तथापि आत्मनः स्वयं ज्योतिष्त्वस्य भानं जागृदवस्थायां स्पष्टतया न भवति इति कृत्वा आत्मनः स्वयं ज्योतिष्त्वावगमनार्थं स्वप्नावस्था आश्रिता। स्वप्नावस्थायां किं भवति इति चेत् तत्र करणानां व्यापारो नास्ति। करणानां व्यापाराभावात् बाह्यज्योतिषां सत्त्वं नास्ति। सूर्यादीनाम् अथवा चक्षुरादीनां ज्योतिषाम् अभावः स्वप्नावस्थायां स्यात्। तदा स्वाप्नविषयान् कः प्रकाशयति इति चेत् तत्रोक्तं मनः अपि अंतःकरणं यद्यपि स्वप्नावस्थायां वर्तते, तथापि अंतःकरणं स्वाप्नान् विषयान् प्रकाशयितुं न शक्नोति। कुतः इति चेत् अंतःकरणं दृश्याकारेण परिणतं वर्तते। यदि अंतःकरणम् एव दृश्याकारेण परिणतं वर्तते, तदा तदेव अंतःकरणं स्वमेव प्रकाशयितुं न शक्नुयात्। यत् अंतःकरणं दृश्याकारेण तिष्ठति, तदेव अंतःकरणं दृश्यानां प्रकाशकं भवितुं नार्हति। तस्मात् तत्र मनसः अतिरिक्तं किञ्चित् ज्योतिरपेक्षितं भवति। तत् किं ज्योतिः इत्युक्ते आत्मज्योतिः। तत्र आत्मना एव ज्योतिषा स्वाप्नाः विषयाः प्रकाश्यन्ते। तस्मादात्मा स्वयं ज्योतिः इति स्वप्नावस्थायाम् आत्मनः स्वयं ज्योतिष्त्वं साधितं वर्तते बृहदारण्यकोपनिषत्। तत्र आत्मनः स्वयं ज्योतिष्त्वसाधनार्थं मनसः दृश्यत्वम् उक्तं वर्तते। अंतःकरणस्य स्वाप्नदृश्यत्वम् उक्तं वर्तते। अंतःकरणं दृश्याकारेण तिष्ठति स्वप्नावस्थायाम् इति। किन्तु अत्र स्वाप्नदृश्याः अविद्यापरिणामाः इत्युच्यते। अत्र एवं चेत् तत्र अंतःकरणं दृश्यत्वेन न तिष्ठति इत्यायाति खलु। यदि अविद्या एव विषयाकारेण परिणमते, तर्हि अंतःकरणं दृश्याकारेण परिणतं नास्ति। तर्हि अंतःकरणम् एव स्वाप्नान् विषयान् प्रकाशयितुमलम्। अंतःकरणम् एव स्वाप्नान् विषयान् प्रकाशयति इति स्वीकर्तुं शक्यते। एवं चेत् आत्मनः स्वयं ज्योतिष्त्वं न सिद्ध्यति। स्वप्नावस्थायाम् आत्मनः स्वयं ज्योतिष्त्वं न सिद्ध्यति इत्यापत्तिः। ननु तदा मनसो दृश्याकारपरिणामानभ्युपगमे, तदा नाम स्वप्नावस्थायां मनसः दृश्याकारपरिणाम अनभ्युपगमे, यदि मनः एव स्वाप्नदृश्याकारेण परिणमते इति न अभ्युपगम्यते, तर्हि
मनसः एव द्रष्टृत्वं सम्भवति। द्रष्टृत्वसम्भवेन मनसः एव द्रष्टृत्वं सम्भवति, प्रकाशकत्वं सम्भवति। यदि मनः एव प्रकाशकं तर्हि आत्मनः स्वयं ज्योतिष्ठं न सिद्ध्येत। एवं सति अत्रायं पुरुषः स्वयं ज्योतिर्भवति इत्येतादृशानां वाक्यानां का गतिः स्यात्? आत्मनः स्वयं ज्योतिष्ट्वा सिद्धिः। स्वप्नावस्थायाम् आत्मनः स्वयं ज्योतिष्ठं न सिद्ध्येत। इत्युक्ते आत्मनः स्वयं ज्योतिष्ठ प्रतिपादिका या प्रक्रिया वर्तते सा प्रक्रिया भज्येत। बृहदारण्यकोपनिषदि आत्मनः स्वयं ज्योतिष्ठ साधनार्थं या प्रक्रिया अवलंबिता सा प्रक्रिया भज्येत इत्यभिप्रायः। तत्र सिद्धान्ती ब्रूते न एवं न। यद्यपि स्वाप्नविषयाः अविद्यापरिणामाः तथापि तत्र मनसः द्रष्टृत्वं नास्ति। कुतः नास्ति इत्येतदुच्यते बहिरिन्द्रियजन्यवृत्त्यभावेन तदानीं मनसः अग्राहकत्वात्। मनसः ग्राहकत्वं कदा वर्तते इति चेत् यदा बहिरिन्द्रियजन्यवृत्तयः सन्ति, यदा बाह्येन्द्रियवृत्तयः सन्ति, तदा एव मनसः ग्राहकत्वं वर्तते। बाह्येन्द्रियाणि विना मनः कदाचिदपि विषयग्रहणे समर्थं न भवति। तस्मात् बहिरिन्द्रियवृत्त्यभावे सति मनसः ग्राहकत्वं न वक्तुं शक्यते। तस्मात् तत्र मनः प्रकाशकम् इति नाभ्युपगन्तुं शक्यते इति समाधानम्। बहिरिन्द्रियजन्यवृत्त्यभावेन स्वप्नावस्थायां बहिरिन्द्रियजन्यवृत्तिः नास्ति। तस्मात् तदानीं मनसः अग्राहकत्वात् मनः ग्राहकत्वेन न उपतिष्ठते। तत्सहकारेणैव तस्य ग्राहकत्वनियमात्। तत्सहकारेण इत्युक्ते बाह्येन्द्रियवृत्तिसहकारेण। बाह्येन्द्रियवृत्तिसहकारेण एव मनसः ग्राहकत्वनियमः। बाह्येन्द्रियवृत्त्यभावे मनसः ग्राहकत्वं न भवति। यद्यपि मनस्तत्र तिष्ठति तथापि मनः ग्राहकत्वेन स्थातुं न शक्नोति, दृश्यत्वेनैव तिष्ठति। सवृत्तिकान्तःकरणावच्छिन्नस्यैव चैतन्यस्य प्रमातृत्वनियमात्। प्रमाता इति कः उच्यते इति चेत् प्रायः अस्माभिः अंतःकरणावच्छिन्नं चैतन्यं प्रमाता इति अस्माभिः प्रायः चिन्त्यते। किन्तु इदानीम् आचार्यो भूते तथा नास्ति। केवलमनावच्छिन्नं मन अवच्छिन्नं चैतन्यं
केवल मन अवच्छिन्नं चैतन्यं प्रमाता न भवति। तर्हि कीदृश अंतःकरणावच्छिन्नं चैतन्यं प्रमाता भवति इति चेत् सवृत्तिकान्तःकरणावच्छिन्नस्यैव चैतन्यस्य प्रमातृत्वनियमात्। यदा अंतःकरणे वृत्तिर्वर्तते, अंतःकरणवृत्तिः यदा वर्तते, तादृश अंतःकरणावच्छिन्नं चैतन्यम् एव प्रमाता भवति। किन्तु स्वप्ने अस्माभिः अंतःकरणवृत्तिः नास्ति इति उच्यते। तत्र तु अविद्यावृत्तिरेव अस्ति, अंतःकरणवृत्तिर्नास्ति इति प्रक्रिया। तस्मात् तत्र तादृशस्य अंतःकरणावच्छिन्नचैतन्यस्य प्रमातृत्वं नास्ति। सवृत्तिकान्तःकरणावच्छिन्नस्य एव चैतन्यस्य प्रमातृत्वनियमात्। तदा अंतःकरणसत्त्वे अपि प्रमात्रभावः। तदा स्वप्नावस्थायां यद्यपि अंतःकरणं वर्तते तथापि प्रमातृत्वं नास्ति। तस्य अंतःकरणस्य वा तदवच्छिन्नचैतन्यस्य वा प्रमातृत्वं स्वप्नावस्थायां नास्ति। तस्मात् मनसः ग्राहकत्वं न भवति इति आत्मनः स्वयं ज्योतिष्त्वं सिद्धं भवति। इदानीम् अपरः प्रश्नः, एतावत्पर्यन्तं स्वप्नदृश्यानां परिणाम्युपादानविषये, परिणाम्युपादानकारणविषये समाधानम् अभिहितम्। स्वप्नदृश्यानां परिणाम्युपादानं कारणम् अविद्या एव इति निश्चितम्। इदानीं स्वप्नदृश्यानाम् अधिष्ठानं किम् इत्येतत् चिन्त्यते। अधिष्ठानम् इत्युक्ते विवर्तोपादानम्। अस्माभिः उपादानद्वयं स्वीक्रियते। एकं परिणाम्युपादानं, परिणाम्युपादानम् अविद्या भवति। अपरं विवर्तोपादानं, विवर्तोपादानं तु सर्वत्र चैतन्यमेव भवति। यथा जगतः विवर्तोपादानं भवति ब्रह्म, ब्रह्म जगतः विवर्तोपादानम् इति सिद्धान्ते उच्यते। तत्र माया परिणाम्युपादानं, ब्रह्म विवर्तोपादानम् इति। विवर्तोपादानम् इत्युक्ते अधिष्ठानम् इत्यभिप्रायः। यत्र जगत् कल्प्यते तत् जगतः विवर्तोपादानम्, जगतः अधिष्ठानम्, अधिष्ठानम् एव विवर्तोपादानम् इत्युच्यते। इदानीम् अधिष्ठानविषये, विवर्तोपादानविषये चिन्ता प्रवर्तते। किम् अधिष्ठानं स्वप्नाध्यासस्य, स्वप्नाध्यासस्य अधिष्ठानं किम्? अधिष्ठानं चैतन्यमेव भवति, किन्तु कीदृशं चैतन्यम् इत्येतद् विचार्यते। मनोवच्छिन्नं जीवचैतन्यम् इत्येके
अत्र पक्षत्रयं वर्तते। आदौ पक्षद्वयं स्वीक्रियते, ततः परम् अपरोऽपि पक्षः आचार्यैरुपस्थाप्यते। मनोवच्छिन्नं जीवचैतन्यम् इति एके केचन वादिनः वेदान्तिनः, केचन इत्युक्ते अन्ये वादिनः न, अस्माकम् एव केचन जनाः वेदान्तिनः एव। मनोवच्छिन्नं जीवचैतन्यम् अधिष्ठानम् स्वप्नाध्यासस्य अधिष्ठानम् इति वदन्ति। मनोवच्छिन्नं जीवचैतन्यं सर्वदा मनोवच्छिन्नं भवितव्यम् इति नियमो नास्ति। अविद्यावच्छिन्नं भवितुमर्हति जीवचैतन्यं, किन्तु स्वप्नावस्थायां यत् मनः वर्तते तन्मनोवच्छिन्नं जीवचैतन्यं, नाम तस्मिन् मनसः प्रदेशे यज्जीवचैतन्यं वर्तते, यत्र मनः अस्ति तत्र यज्जीवचैतन्यं वर्तते, तादृशं जीवचैतन्यं स्वप्नदृश्यानाम् अधिष्ठानम् इति केचन जनाः एवम् अभिप्रयन्ति। अपरः पक्षः वर्तते, मूलाज्ञानावच्छिन्नं ब्रह्मचैतन्यम् इति अपरे। अन्येषां मतं ब्रह्मचैतन्यम् एव इति। मूलाज्ञान अवच्छिन्नं ब्रह्मचैतन्यम् एव स्वप्नदृश्यानाम् अधिष्ठानम् इति। एकस्मिन् पक्षे जीवचैतन्यम् अधिष्ठानम्, अन्यस्मिन् पक्षे मूलाविद्यावच्छिन्नं ब्रह्मचैतन्यम् एव ब्रह्मचैतन्यम् अधिष्ठानम्। वस्तुतः मूलाज्ञानावच्छिन्नं ब्रह्मचैतन्यं तु व्यावहारिकस्य जगतः अधिष्ठानं भवति। इदं व्यावहारिकं जगत् कुत्र कल्पितम् इति चेत् मूलाज्ञानावच्छिन्ने ब्रह्मचैतन्ये एव कल्पितं भवति। अविद्योपहिते ब्रह्मचैतन्ये एव कल्पितं वर्तते व्यावहारिकं जगत्। यथा इदं व्यावहारिकं जगत् ब्रह्मचैतन्ये कल्पितमस्ति, तथैव स्वाप्नानि दृश्यान्यपि तत्रैव कल्पितानि सन्ति इति एतेषां मतं। नाम अस्मिन् मते, द्वितीयमते, व्यावहारिकजगतः प्रातिभासिकस्य जगतश्च अधिष्ठानम् एकमेव इति स्वीकृतं भवति द्वितीये पक्षे। किन्तु प्रथमे पक्षे भेदः कृतो भवति। व्यावहारिकस्य जगतः अधिष्ठानं ब्रह्मचैतन्यं, किन्तु स्वाप्नस्य जगतः, स्वाप्नस्य अध्यासस्य अधिष्ठानं जीवचैतन्यं, तदपि मनोवच्छिन्नं जीवचैतन्यम् इति। किं श्रेयः? अनयोः कः पक्षः श्रेयान्? पूर्वमपि एतादृशः प्रश्नः पृष्टः आसीत्। स्वप्नस्य अध्यासस्य उपादानम् अधिकृत्यापि ईदृशः प्रश्नः पृष्टः आसीत्। तत्र उत्तरः पक्षः श्रेयानित्यवोचदाचार्यः। किन्तु अत्र कोऽपि पक्षः श्रेयान् इति न वदति।
मतभेदेन उभयम् अपि श्रेयः। उभयम् अपि सम्यगेव। मतभेदेन एकस्मिन् मते एकः पक्षः श्रेयात्, अपरस्मिन् मते अपरः पक्षः श्रेयात्। कस्मिन् मते इत्युक्ते केषाञ्चिन् मते अज्ञानानां नानात्वं स्वीक्रियते, नानाज्ञानपक्षः वर्तते। तेषां मते प्रथमः पक्षः साधीयान्, किन्तु केचन एकाज्ञानवादिनः सन्ति, एकमेव अज्ञानम् इति वदन्ति। तेषां मते द्वितीयः पक्षः साधीयान्। मतभेदेन उभयम् अपि। तथा हि एतदेव स्पष्टीक्रियते कथम् एकैकः पक्षः मतभेदेन श्रेयान् भवति इति। जाग्रद्बोधेन स्वप्नभ्रमनिवृत्त्यभ्युपगमात् अधिष्ठानज्ञानादेव च भ्रमनिवृत्तेः ब्रह्मचैतन्यस्य च अधिष्ठानत्वे संसारदशायां तज्ज्ञानाभावात् ज्ञाने वा सर्वद्वैतनिवृत्तेः न जाग्रद्बोधात् स्वप्ननिवृत्तिः स्यात्। प्रथमः पक्षः कथं साधीयान् भवति इत्येतदुच्यते। प्रथमः पक्षः द्वितीयपक्षापेक्षया कैः हेतुभिः श्रेयान् भवति इत्येतदुच्यते। जाग्रद्बोधेन स्वप्नभ्रमनिवृत्त्यभ्युपगमात्। यदा जाग्रद्बोधो भवति, जाग्रद्बोधेन स्वप्नभ्रमनिवृत्त्यभ्युपगमात्, स्वप्नभ्रमस्य निवृत्तिर्भवति। यदा जाग्रद्बोधो जायते, जाग्रद्बोधः इत्युक्ते जाग्रदवस्थायाः यत् प्रथमं ज्ञानम् उदेति, अहं जागर्मि इति यत् प्रथमं जाग्रदवस्थायाः ज्ञानम् उदेति। इदानीमपि चक्षुः न उन्मीलितं वर्तते, तथापि प्रथमं ज्ञानं जायते जागृतावस्थायाः। तदा स्वप्नभ्रमनिवृत्त्यभ्युपगमात्, स्वप्नभ्रमस्य निवृत्तिः अभ्युपगम्यते। यदा जागृतावस्थायाः प्रथमं ज्ञानं जायते, अहं जागर्मि इति, तदा स्वप्नभ्रमस्य निवृत्तिः अभ्युपगम्यते। अधिष्ठानज्ञानादेव च भ्रमनिवृत्तेः अपरः नियमः वर्तते, अधिष्ठानज्ञानात् भ्रमनिवृत्तिः इति। यदा अधिष्ठानस्य ज्ञानं जायते, तदा भ्रमस्य निवृत्तिर्भवति, अध्यासस्य निवृत्तिर्भवति इति सर्वत्रापि नियमो वर्तते। शुक्तिरजतादिष्वपि स्थलेषु अयमेव नियमः स्वीक्रियते। ब्रह्मचैतन्यस्य च अधिष्ठानत्वे, तस्मात् यदि ब्रह्मचैतन्यम् एव अधिष्ठानत्वेन स्वीक्रियते, यदि ब्रह्मचैतन्यम् एव स्वाप्नस्य अध्यासस्य अधिष्ठानम् इत्युच्यते, तर्हि संसारदशायां तज्ज्ञानाभावात्, संसारदशायां
ब्रह्मणः ज्ञानम् अस्माकं नास्ति। प्रायः संसारिणः एव जागरणं प्राप्नुवन्ति जाग्रति स्वप्नात्। संसारिणः यदा स्वप्नावस्थायाः जाग्रति तदा तेषां स्वप्नावस्था स्वप्नभ्रमनिवृत्तिर्भवति वा न वा? संसारिणामपि भवति खलु। संसारिणामपि जागरणसमये स्वप्नभ्रमस्य निवृत्तिः दृश्यते। यदि ब्रह्मैव स्वप्नस्य भ्रमस्य अधिष्ठानम् इत्युच्यते तदा स्वप्नभ्रमः कदा निवर्तेत? स्वप्नभ्रमः ब्रह्मज्ञाने सत्येव निवर्तेत। कुतः इति चेत् अधिष्ठानज्ञानादेव अध्यासस्य निवृत्तिर्भवति इति नियमात्। यदि अधिष्ठानज्ञानादेव अध्यासस्य निवृत्तिर्भवति तर्हि स्वाप्नभ्रमस्य निवृत्तिः स्वाप्नभ्रमस्य अधिष्ठानस्य ज्ञानादेव भवेत्। स्वाप्नभ्रमस्य अधिष्ठानं यदि ब्रह्मचैतन्यम् इत्युच्यते तर्हि यावत् ब्रह्मज्ञानं स्वप्नं न निवर्तेत इति इत्यापत्तिर्वर्तते। ज्ञानेव सर्वद्वैतनिवृत्तेः अपि च यदि एवमुच्यते, यदि जागरणसमये एव ब्रह्मज्ञानं भवति तस्मात् तत्र स्वप्नभ्रमः निवर्तते इत्युच्यते चेत् तर्हि ब्रह्मज्ञाने सति संसारोऽपि निवर्तेत। स्वप्नात् जागरिते सति संसारोऽपि निवर्तेत। तथा सति इदानीं पूर्वपक्षी एवम् अस्माभिरवगन्तव्यं स्पष्टतायै। पूर्वपक्षी ब्रूते स्वप्नस्य इदानीं ब्रह्मचैतन्यं स्वाप्नभ्रमस्य अधिष्ठानम् इत्येतत् पूर्वपक्षत्वेन स्वीकृत्य चिन्तयामः। पूर्वपक्षी ब्रूते ब्रह्मचैतन्यम् एव स्वाप्नभ्रमस्य अधिष्ठानम् इति। तदा वयं पृच्छामः, एवं चेत् जागरणसमये ब्रह्मणः ज्ञानं भवति वा न वा इति। यदा कश्चन जागर्ति तदा तस्य ब्रह्मज्ञानं भवति वा न वा? यदि न भवति इत्युच्यते, यदि पूर्वपक्षी न भवति इति वदति तर्हि वयं वदामः तर्हि अधिष्ठानज्ञानं न भवति तस्य। यदि अधिष्ठानज्ञानं नास्ति तर्हि भ्रमोऽपि न निवर्तेत इति कृत्वा तर्हि स्वप्नस्य निवृत्तिरेव न स्यात्। जागरिते सत्यपि स्वप्नभ्रमस्य निवृत्तिरेव न स्यात् यदि ब्रह्मज्ञानं न भवति। तत्परिहारार्थं यदि पूर्वपक्षी भवतीति वदति, जागरिते एव ब्रह्मज्ञानं भवति तस्मात् स्वप्नभ्रमस्य निवृत्तिर्भवति इति पूर्वपक्षी समाधानं ब्रूते चेत् तर्हि वयं ब्रूमः, एवं चेत् जागरणे एव संसारोऽपि निवर्तेत। यदि ब्रह्मज्ञानं वर्तते चेत् संसारस्यापि निवृत्तिः स्यात्। तर्हि सकृज्जागरणम् एव पर्याप्तं भवति मोक्षार्थं। मोक्षार्थं
श्रवणादिकं नापेक्षितं भवति। सकृज्जागरिते सत्येव कश्चन मुक्तः स्यात्। ज्ञाने वा सर्वद्वैतनिवृत्तेः न जाग्रद्बोधात् स्वप्ननिवृत्तिः स्यात्। तस्मात् जाग्रद्बोधात् स्वप्ननिवृत्तिः इति वक्तुं न शक्यते। यदि ब्रह्मचैतन्यम् एव स्वप्नदृश्यानाम् अधिष्ठानम् इत्युच्यते तर्हि ईदृशी आपत्तिर्भवति। तस्मात् स्वप्नस्य अधिष्ठानत्वेन ब्रह्मचैतन्यादतिरिक्तं किञ्चित् चैतन्यं कल्पनीयं भवति। तस्मात् मनोवच्छिन्नं जीवचैतन्यम् एव अधिष्ठानम् इति कल्पनं वरम्। अपि च मनोवच्छिन्नं जीवचैतन्यम् एव अधिष्ठानम् इत्यत्र श्रुतेरपि समर्थनं किञ्चित् वर्तते इत्याचार्यः प्रदर्शयति। स हि कर्ता इति च जीवकर्तृत्वश्रुतेः। स हि कर्ता इति स्वप्नस्य जीवकर्तृत्वं श्रूयते। तस्मादपि जीवचैतन्यम् एव अधिष्ठानम् इति पक्षः आदरणीयः इत्यभिप्रायः। एतन्मतभेदेन उच्यते। अग्रे अन्यत् मतम् अपि आश्रित्य प्रदर्श्येत ब्रह्मचैतन्यम् एव अधिष्ठानं भवितुमर्हति इति। एकस्मिन् मते ईदृशः पक्षः साधीयान् इत्येव अभिप्रायः। एतदेव सम्यगिति न। कयाचित् दृष्ट्या अस्य पक्षस्य श्रेयस्त्वं वर्तते इत्यभिप्रायः। अपि च ब्रह्मचैतन्यस्यैव अधिष्ठानत्वस्वीकारे अन्योपि कश्चन दोषः भवेत्। तत् किम् इति चेत् आकाशादिप्रपञ्चवत् सर्वसाधारण्यापत्तेश्च यदि ब्रह्मचैतन्यम् एव स्वाप्नाध्यासस्य अधिष्ठानं तर्हि आकाशादिप्रपञ्चवत् अयं व्यावहारिकः प्रपञ्चः ब्रह्मचैतन्ये अध्यस्तः। यः ब्रह्मचैतन्ये अध्यस्तः प्रपञ्चः सः प्रपञ्चः सर्वान् प्रति साधारणः भवति। इत्युक्ते यः प्रपञ्चः मया अनुभूयते स एव प्रपञ्चः अन्यैरप्यनुभूयते। किन्तु स्वाप्नविषये तथा नास्ति। यत् स्वप्नं मया अनुभूयते तत् अन्यैर्नानुभूयते। स्वप्ने यः गजः यः व्याघ्रः मया अनुभूयते सः अन्यैर्नानुभूयते। यदि ब्रह्मचैतन्यम् अधिष्ठानमिति स्वीक्रियते तर्हि मया यः स्वप्नः अनुभूयते सः सर्वैरेव अनुभूयेत इति दोषो वर्तते। कुतः? ब्रह्मचैतन्यं सर्वेषां साधारणं वर्तते। मम ब्रह्मचैतन्यम् अन्यत्, भवतः ब्रह्मचैतन्यम् अन्यत् इति व्यवस्था न कर्तुं शक्यते।
आकाशादिप्रपञ्चवत् सर्वसाधारण्यापत्तेश्च आकाशादि व्यावहारिकप्रपञ्चवत् स्वाप्नदृश्यानाम् अपि सर्वसाधारण्यं प्रसज्येत इति अपरः दोषः। द्वितीये पक्षे अपरः दोषः। तस्मात् न मूलाज्ञानावच्छिन्नं ब्रह्मचैतन्यम् अधिष्ठानं मूलाज्ञानावच्छिन्नं ब्रह्मचैतन्यं स्वाप्नप्रपञ्चस्य अधिष्ठानं न भवितुमर्हति इति एकः पक्षः। तत्र कश्चन आक्षेपः तस्य समाधानम् इत्यादिकं वर्तते। तत् अपरस्मिन् अवसरे पश्यामः, द्रक्ष्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।